विश्वतो मुखः विश्वेश्वरो विश्वयोनिर्नियतात्मा जितेन्द्रियः कालाश्रयः कालकर्ता कालः कालनाशनः महायोगी महाबुद्धिर्महात्मा सुमहाबलः प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भवित्मात्मा भूतान्तःकरणः शिवः शरण्यः कमलानन्दो नन्दनो नन्दवर्धनः वरेण्यो वरदो योगी सुसंयुक्तप्रकाशकः वाक्प्राणपरं प्राणः प्रीतात्मा प्रियतः प्रियः नयः सहस्रपात्साधुर्दिव्यकुण्डलमण्डितः अव्यङ्गधारी धीरात्मा प्रचेता वायुवाहनः समाहितमतिर्धाता विधाता कृतमङ्गलः तपर्दी कल्पकृद्रुदः सुमना धर्मवत्सलः समायुक्तो विमुक्तात्मा कृतात्मा कृतिनङ्वरः अविचिन्त्यं व्यपुश्रेष्ठो महायोगी महेश्वरः कान्तः कामादिरादित्यो नियतात्मा निराकुलः कामः करुणिकः कर्ता कमलाकरबोधनः सप्तसप्तिर्चिन्त्यात्मा महाकारुणिकोद्यमः सञ्जीवनो जीवनाथो जगज्जीवो जगत्पतिः अजयो विश्वनीलयः संविभागो वृषध्वजः वृषकपिः कल्पकर्ता कल्पान्तःकरणो रविः एकचक्ररथो मौनी सुरथो रथिनङ्वरः अक्रोधनो रश्मिमाली तेजोराशिर्विभावसुः दिव्यकृत्तिनकृद्देवो देवदेवो दिवस्पतिः धीरनाथो हविहोर्ता दिव्यबाहु दिवाकरः यज्ञो यज्ञपतिः पुषा स्वर्णरेतः परावरः परापरज्ञसतरुणीर्अंशुमाली मनोहरः राज्ञः प्रजापतिः सूर्य सविता विष्णुरंशुमान् सदा गतिर्गन्धबाहो विहितो विधिराशुगः पतङ्गः पतगः स्थाणुर्विहङ्गो विहगोवरः हर्यश्वो हरिताश्चश्च हरिदर्शो जगत्प्रियः चङ्वकः सर्वतोमानो भवितात्मा विषग्वरः आलोककृल्लोकनाथो लोकलोकनमस्कृतः कालकल्पान्तको वह्निस्तपनः सम्प्रतापनः विरोचनो विरूपाक्षः सहस्राक्षः पुरन्दरः सहस्ररश्मिर्मिहिरो विधिधाम्बरभूषणः खगः प्रतर्दनो धान्यो हयगो वाग्विशारदः श्रीमाक्षशिशिरो वाङ्मी श्रीपतिः श्रीनिकेतनः श्रीकण्ठः श्रीधरः श्रीमान् श्रीनिवासो पशुप्रदः कामचारो महामायो महेशो विदिताशयः तीर्थक्रियावान् सुनयो विभवो भक्तवत्सलः कीर्तिः कीर्तिकरो नित्य कुण्डली कवचीरति हिरण्यरेतसप्तश्च प्रयतात्मा प्ररङ्तपः बुद्धिमान् अमरा श्रेष्ठो रुचिष्णो पातशासनः समुद्रो धनदो धाता मान्धाता कश्मलापः तमग्नो भ्रान्तः वह्निर्भूतान्तःकरणो गुहः पशुमान् प्रयतानन्दो भूतेशः श्रीमातवरं नित्यादितो नित्यरथः सुरेश सुरपूजितः अजितो विजयो जेता
सर्वज्ञः सर्वसः सर्वशत्रुनिवारणः प्रांशुर्विद्योतनो द्योतोः सहस्रकिरणः कृतिः केयूर्भूषणोद्भाषी भाषितो भाषणो नलः षडण्यतिहरो होता अद्युतः खगसत्तमः सर्वदूतो महाद्योतो सर्वदूतीकरो मलः कल्याणकल्याणाकरः कल्पः कल्पकरः कविः कल्याणकृतः कल्पवपुः सर्वकल्याणभाजनः शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रशमप्रियः उदारकर्मसूनयः सुवर्चा वर्चसोज्ज्वलः वर्चस्वी वर्चशामीशस्त्रैलोक्येषु वशानुगः तेजस्वीषु शयंवर्णी वर्णाध्यक्षो बलप्रियः यशस्वी वेदनिलयस् तेजस्वी प्रकृतिस्थितः आकाशगः शीघ्रगतिराशुगः श्रुतिमान् खगः गोपतिर्गः देवेशो गोमानेकः प्रभञ्जनः जनिता प्रजगण्डीवो दीपः सर्वप्रकाशकः कर्मसाक्षी योगनित्यो नभस्वान् असुरान्तकः रक्षोघ्नो विघ्नशमनः किरीटी सुमनः प्रियः मरीचिमाली सुमति कृतातीथो विशेषतः शिष्टाचारः शुभाकारः स्वचाराचार तत्परः मन्दारो माठरो रेणुः गोवनः पक्षिणां गुरुः स्वविशिष्टो विशिष्टात्मा मेधेयो ज्ञानशोभनः महाश्वेता प्रियो ज्ञायः सामगो मोददायकः सर्ववेदप्रगीतात्मा सर्ववेदोकयालयः वेदमूर्तिश्चतुर्विदो वेदवृत् वेदपारगः क्रियावान् अतिरोचिष्णुर्वर्यांश्च वरप्रदः व्रतधारी व्रतधरो लोकबन्धुरलङ्कृतः अलङ्कारक्षरो दिव्य विद्यवान् विदिताशयः अकारभूषणो भूष्वो भूष्णुर्भवनपूजितः चक्रपाणिर्वज्रधरः सुवेशो लोकवत्सलः राज्ञपतिर्महाबहु प्रकीर्तिविकृतर्गुणः अन्धकारपः श्रेष्ठो योगवर्तो युगाधिकृत् अप्रमेयः सदा योगी निरहङ्कार ईश्वरः शुभप्रदः शुभशोभा शुभकर्मा शुभस्पदः सत्यवान् प्रीतिमानर्चो हकारो वृद्धिदो नलः बलभृत् बलगो बन्धुर्बलवान् हरिणाङ्वरः अनङ्गो नागरानीन्द्रः पद्मयोगिर्गणेश्वरः संवत्सरः ऋतुर्नेता कालचक्रप्रवर्तकः पद्मेश्वरः पद्मयोनिर्प्रभवो नरसदुतिः सुमूर्तिः सुमतिः सोमो गोविन्दो जगदादिजः पितवासः कृष्णवासा दिग्वासातीन्द्रियहरि अतीन्द्रनेकरूपात्मा स्कन्दः परः पुरञ्जयः शक्तिमान् सुरदृग्वशान् मोक्षहेतुर्योनिजयः सर्वदर्शोदितो दर्शो दुःस्वप्नाशुभनाशनः मङ्गल्यकर्तकर्णीवेगवान् कश्मलापः स्पष्टाक्षरो महामन्त्रो विशखो यजनप्रियः विश्वकर्मा महाशक्तिर्ज्योतिरीश विहङ्गमः विचक्षणो दक्ष इन्द्रः प्रत्यूह प्रियदर्शनः अश्विनो वेदनीलयो वेदविद् विदिताशयः प्रभाकरो जितरिपुः सुजनो ऋणसारथिः कुबेरसुरथो स्कन्धो महितो विहितो गुहः ग्रहराजो
सुरसं सुमतिः सुभक् शुभा मनोमाल्यदामा ग्रीतहारो हरिप्रियः ब्रह्मप्रचेत प्रतीर्थ प्रतीतात्मा स्थिरात्मकः शतबिन्दु शतमघो गरियाण अनलप्रभुः धीरो महत्करो धन्यः पुरुषो पुरुषोत्तमः विद्याधराधिराजो हि विद्यावान् भूतिदस्थितः अनिर्देश्य वपुः श्रीमान् विश्वात्मा बहुमङ्गलः सुस्थितः शुरतः स्वर्णो मोक्षधारणिकेतनः निर्दन्दो दन्दः सर्गः सर्वगसम्प्रकाशयः दयालुः शुष्मरी शान्ति हेमखेमस्थितिप्रियः भूतरो भूपतिर्वक्ता पवित्रात्मा त्रिलोचनः महावराह प्रियकृत् दाता भोक्ता भयप्रदः चतुर्वेदधरो नित्यो विनिद्रो विविधाशनः चक्रवर्ती धृतिकर सम्पूर्णो हतमहेश्वरः विचित्ररथ एकाकी सप्तसप्तिः परात्परः सर्वोदधि स्थितिकारः स्थितिस्थेयस्थितिप्रियः निष्कलः पुष्करणीभो वसुमान् वसवप्रियः वसुमान् वासवस्वामी वसुराता वसुप्रदः बलवान् ज्ञानवांस्तत्त्वम् ओङ्कारस्त्रिषु संस्थितः सङ्कल्पयो निधिर्नकृत् भगवान् करणपः नीलकण्ठो धनाध्यक्षश्चतुर्वेद प्रियंवदः वषट्कारो हुतं होता स्वाहाकारो हुताहुतिः जनार्दनो जनानन्दो नरो नारायणोऽम्बुदः स्वन्नागक्षपनो वायु सुरसुरनमस्कृतः विग्रहो विमलो विन्दुर्विशुको विमलत्वतिः दोतिदो दोतनो विद्वान् विविद्वान् वरदो बलि धर्मयो निर्महात्महो विष्णुभ्राता सनातनः सावित्री भावितो राजा विस्मृतो विघ्नविराट् सप्तार्चि सप्ततुरग सप्तलोकनमस्कृतः सप्ननोह जगन्नाथ सुमना शुभनप्रियः सर्वात्मा सर्वकृत्सृष्टिः शक्तिमान् सप्तमी प्रियः सुमेधा माधवो मेध्यो माधवी मधुसूदनः अङ्गिरा गतिकालज्ञो धूमकेतु सुकेतनः सुखी सुखप्रदः सौख्यं कामिकान्तिप्रियो मुनिः सन्तापनः सन्तपनः आतपीतपसंपतिः उग्रश्रवासहस्रोष्ठः प्रियङ्कारो प्रियङ्करः प्रीतो विमुञ्यरोधोदो जीवनो जगताङ्पतिः जगत्पिता प्रीतमाना सर्वस्वर्वगुहावलः सर्वगो जगदानन्दो जगन्नेता सुरारिः श्रेयः श्रेयस्करो ज्यायानुत्तमोत्तम उत्तमः उत्तमोऽथ महामेरुर्धारणो धरणीधरः धराधरो धर्मराजो धर्माधर्मप्रवर्तकः रथाध्यक्षो रथपतिः परमाणुमितानलः उत्तरोऽनुत्तरोस्तापि तारापतिर्पाङ्पतिः पुण्यसङ्कीर्तनः पुण्यो हेतुर्लोकत्रयाश्रयः स्वर्भानुविर्हकारिष्टो विशिष्टो कृष्टकर्मकृत् व्याधिप्राणाशनः क्षेमः शूरः सर्वजितम्बरः एकनाथो रथाधीशः शनैश्चर पितासितः वैवशत्वगुरु मृत्युर्धर्मनित्यो महाव्रतः प्रलम्बहार सञ्चारी प्रत्युत्तोदुतितो नलः सन्तानकृत्परो मन्त्रो मन्त्र
शेषः सत्तरजस्तमः द्वितातपत्रः प्रतिमो विर्मीषनिर्णयस्थितः अहिंसकः शुद्धमतिर्द्वितीयो विमर्दनः सर्वदो धनदो मोक्षो विहारी बहुदायकः ग्रहनाथो ग्रहपतिर्गहेशस्तिमिरापः मनोहर वपुः शुभ्रः शोभनः सुप्रभाननः सुप्रभाकारः सुनेत्रो निक्षुभापतिः प्राग्रिप्रिया शब्दकरो ग्रहेशस्तिमिरापः शैहिकेयरिपुर्देवो वरुदो वरनायकः चतुर्भुजो महायोगी भोगीश्वरपतिस्तथा अनादिरूपदीतिजो रत्नकान्तिः प्रभामयः जगत्प्रदीपविस्तीर्णो महाविस्तीर्णमण्डलः रथस्वर्ण शरीरधृक् नीरालम्बो गगनरो धर्मकर्म प्रभाकृत् धर्मात्मा कर्मणा साक्षी प्रत्यक्ष परमेश्वरः मेरुसेवी सुमेधावी मेरुरक्षाकरो महान् आधर भूपुरतिमांस्तथा च धनधान्यकृत् पापसन्तापसंहर्ता मनोवाञ्छितदायकः लोकहर्ता राज्यदायी रमणीय गुणोनिनि कालत्रयानन्दरूपो मुनिवृन्द नमस्कृतः सन्धरागकरसिद्ध्यः सन्धवन्दनवन्दितः साम्राज्यदाननिरतः समाराधनतोषवान् भक्तदुःखक्षयकरो भवसागरतारकः भयापहर्त भगवान् अप्रमेयपराक्रमः मनुस्वामी मनुपतिर्मान्यो मनन्तराधिपः इति श्री सूर्यसहस्रनामस्तोत्रं सम्पूर्णम्।